वेङ्कटपतेर्विष्णो परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल्मङ्गा पद्मनाभप्रिया अलमेल्मङ्गा पद्मोद्भवा पाहि अलमेल्मङ्गा पद्मालया पाहि अलमेल्मङ्गा। ఓం నమో భగవత్యై పద్మహస్తాయై నమో నమః. శుభోదయం. శుభాన్ని అందించేటువంటి చక్కని శ్రీ క్రోధీనామ సంవత్సరం, దక్షిణాయనం, వర్ష ఋతువు, భాద్రపద మాసం, శుక్లపక్షంతో కూడినటువంటి చక్కని దశమి తిథిపూర్వకంగా సాగుతూ ఉన్నటువంటి అందమైన శుక్రవారం నాడు అదిగో అద్భుతమూర్తి పద్మకాసార మధ్యగత అని నిరంతరం కీర్తించబడుతున్నటువంటి దివ్య యువతి స్వరూపంతో ప్రకాశిస్తున్నటువంటి మాతృమూర్తి పద్మావతీదేవి తమ యొక్క నిత్య తిరు కళ్యాణోత్సవ విశేషాన్ని నిర్వహించుకోవడానికి సన్నద్ధమై అద్భుతమైన అందమైన పవిత్రమైనటువంటి చక్కని పసుపు పచ్చని కళ్యాణ పట్టు వస్త్రాన్ని ధరించి ఆశీర్వదిస్తూ అనుగ్రహిస్తున్న శుభక్షణాలు. శ్రీ వెంకటేశ మహిషీ శ్రీతకల్పవల్లీ పద్మావతీ విజయతామిహ పద్మహస్తా. శ్రీవేంకటాఖ్యధరణీ భృతుపత్యకాయాం యా శ్రీసుకస్య నగరే కమలాకరే భూత్. అందమైనటువంటి చక్కని కళ్యాణ పట్టు వస్త్రాన్ని ధరించినటువంటి పద్మకన్యక వెంకటేశ్వర హృదయనాయికగా చక్కగా ఆశ్రిత కల్పవల్లిగా ప్రకాశించే అమ్మా పద్మావతి చక్కగా ప్రకాశిస్తూ మా యొక్క హృదయాలలో మీ అందమైనటువంటి స్వరూపాన్ని కరుణారసపూరితమైనటువంటి మీ విశేషంతో కూడిన స్వరూపాన్ని అందివ్వవాని ప్రార్థిస్తుండగా స్వీకరిస్తున్నారు కళ్యాణం. గోవింద. अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे. वैश्वदेवी पुनति देव्यागातु यस्यै बह्वीस्तनवो वेदपृष्ठाः तया वदन्तस्य धमाद्येषु वयग्स्यामपतयोरहीणां वैश्वानरो रश्मिभिर्मा पुनातो वातप्राणेन शिरोमयो भूः. द्यावा पृथिवी पैसापयोभिरतावली यज्ञे मा पुनीतां बृहद्भिः सविदस्त्रुभिः वरजिष्ठैर्देवमन्मभिः. अग्ने दक्षये पुनः हिमा येन देवा पुनता येनापो दिव्यङ्गितः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे. यः पावमानीरध्येति ऋडभिः सम्भृत गण्डसं सर्वगं सपूतमस्नाति सुधितं मातरिस्वना पावमानीर्यो अध्येति ऋषभिः सम्भृत गण्डसं तस्मै सरस्वती दुहे क्षीरकं सत्पिर्मधूतकं पावमाने स्वस्तिनेः सुदुघाहि पयस्वतीः ऋषभिः सम्भृतोरतः ब्राह्मणेष्टमृतकं हितं पावमानेर्दिशन्तु नः. इमल्लोकमथो अमुङ्कामान् समर्थयन्तु नः. देवीर्देवैः समाभृताः पावमाने स्वस्तिनेः सुदुघाहि घृतश्चितः ऋषभिः सम्भृतोरतः ब्राह्मणेष्टमृतकं हितं येन देवा पवित्रेण आत्मानं प्रणते सदा. पावमान्यपुनन्तु मा प्राजापत्यं पवित्रं
चतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्मपुरी महेन्द्रस्य नीति सह मा पुनातो सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रवृणाभिपुनातमः मूर्जेन्त्या पुनातो भूर्भुवस्वः तत्संजोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः जिगादुभेटितं तन्नास्तद्विपदे सञ्जतिष्पदे ॐ शान्तिः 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 निरवृत भागस्संजोषस्वस्वाहाग्नेत्रेभ्यो देवेभ्यः पुरःसद्भ्यः स्वाहा यमनेत्रेभ्यो देवेभ्यो दक्षिणसद्भ्यः स्वाहा विश्वदेवनेत्रेभ्यो देवेभ्यः पश्चात्सद्भ्यः स्वाहा मित्रावरोणनेत्रेभ्यो वा मरुन्नेत्रेभ्यो वा देवेभ्यः उत्तरसद्भ्यः स्वाहा सोमनेत्रेभ्यो देवेभ्यः उपरिसद्भ्यो द्वस्वद्भ्यः स्वाहा ये देवा अग्निनेत्राः पुरः सदस्तेभ्यः स्वाहा ये देवा यमनेत्रा दक्षिणसदस्तेभ्यः स्वाहा ये देवा विश्वदेवनेत्राः पश्चात्सदस्तेभ्यः स्वाहा ये देवा मित्रावरोणनेत्रा वा मरुन्नेत्रा वोत्तरसदस्तेभ्यः स्वाहा ये देवा सोमनेत्रा उपरिसदोद्वस्वन्दस्तेभ्यः स्वाहा अग्ने सहस्वपुषामा अभिमादेरपास्य दुष्टरस्तरन्नरादेर्वर्चोदा यज्ञवाहसे देवस्य त्वा सवितः प्रासावेश्विनोर्बाहुभ्याम् ओष्णहस्ताभ्याम् उपाज्ञशोर्देव्य न जुहोमि हतज्ञ रक्षस्वाहा रक्षासां वावधाय वधिष्म रक्षो पुष्यत्वा वधाय मम वधिष्म योषाणोद्वाच्यस्य वेतु स्वाहा अवो देवा मधो मदेरगृह्णन्नोर्जस्वते राजस्वश्चितात्माः यथो मित्रावरोणा अभ्यषिञ्जन्याभिरिन्द्रमनयन्मत्यरातेः विष्णावोर्मिराशिराक्षुदाराष्ट्रं मे देहि स्वाहा विष्णावोर्मिराशिराक्षुदा राष्ट्रममुष्मे देहि वृषसेनाशिराक्षुदाराष्ट्रं मे देहि स्वाहा वृषसेनाशिराक्षुदा राष्ट्रममुष्मे देहि अर्धेतत्सराक्षुदाराष्ट्रं मे दत्त स्वाहा अर्धेतत्सरा
कृदाराष्ट्रममुष्णे दत्ता ओजस्वते स्थराकृदाराष्ट्रं मे दत्त स्वाहोजस्वते स्थराकृदाराष्ट्रममुष्णे दत्ता आपः परिभागिने स्थराकृदाराष्ट्रं मे दत्त स्वाहापः परिभागिने स्थराकृदाराष्ट्रममुष्णे दत्ता अपां पदेरसिराकृदाराष्ट्रं मे देहि स्वाहा पां पदेरसिराकृदाराष्ट्रममुष्णे देहि अपां गर्भोऽसिराकृदाराष्ट्रं मे देहि स्वाहा पां गर्भोऽसिराकृदाराष्ट्रममुष्णे देहि सूर्यवर्चसस्थराकृदाराष्ट्रं मे दत्त स्वाहा सूर्यवर्चसस्थराकृदाराष्ट्रममुष्णे दत्ता सूर्यत्वचस्थराकृदाराष्ट्रं मे दत्त स्वाहा सूर्यत्वचस्थराकृदाराष्ट्रममुष्णे दत्ता व्रजकृतस्थराकृदाराष्ट्रं मे दत्त स्वाहा व्रजकृतस्थराकृदाराष्ट्रममुष्णे दत्ता पाशास्थराकृदाराष्ट्रं मे दत्त स्वाहा पाशास्थराकृदाराष्ट्रममुष्णे दत्ता मां दास्थराकृदाराष्ट्रं मे दत्त स्वाहा मां दास्थराकृदाराष्ट्रममुष्णे दत्ता चत्वारे स्थराकृदाराष्ट्रं मे दत्त स्वाहा चत्वारे स्थराकृदाराष्ट्रममुष्णे दत्ता जनभृतस्थराकृदाराष्ट्रं मे दत्त स्वाहा जनभृतस्थराकृदाराष्ट्रममुष्णे दत्ता विश्वभृतस्थराकृदाराष्ट्रं मे दत्त स्वाहा विश्वभृतस्थराकृदाराष्ट्रममुष्णे दत्ता श्रेष्ठास्थराकृदाराष्ट्रं मे दत्त स्वाहा श्रेष्ठास्थराकृदाराष्ट्रममुष्णे दत्ता आपस्वराज्ञस्थराकृदाराष्ट्रोऽस्माकं ब्राह्मणानाज्ञराजा सोमस्य त्वषेरस्य अग्नये स्वाहा सोमाय स्वाहा सवित्रे स्वाहा ओष्णे स्वाहा बृहस्पतये स्वाहा स्वाहा गशाय स्वाहा श्लोकाय स्वाहा घोषाय स्वाहा भगाय स्वाहा अर्यम्णे स्वाहा सवेतुर्वप्रसव उत्पूर्णाम्यच्छद्रेण पवित्रेण सूर्यस्य रश्मिभिः अने भ्रष्टमसि वाचो बन्धुस्तपोजा सोमस्य दात्रमासि स्वाहा राजस्वाहा शतमाधोद्युम्निरापायेता अनाधृष्टा अपस्योपसान्नाः वत्स्यासु चक्रे वरुणः सधस्थमपाग्य शिशुर्मातृतमास्मन्तः क्षत्रस्योल्बामसि क्षत्रस्य जरायवसि क्षत्रस्य नाभिरसि क्षत्रस्य योनिरसि इन्द्रस्य वार्त्राघ्नमसि त्वयायं वृत्रं मध्यान् मित्रस्यासि
वरुणस्यासे रुजासे ध्रुवासे क्षुपासे पातेनं प्राञ्चं पातेनं प्रत्यञ्चं पातेनं तिर्यञ्च दिग्भ्यः पाता आविर्मार्या आवित्तो अग्निर्ग्रहपादिरावित्त इन्द्रो वृद्धश्रावा आवित्तः पूषा विश्ववेदा आवित्तौ मित्रावरुणो धृतौ रातौ आवित्तेद्या वा पृथिवे विश्वशम्भो आवित्तादितिरुषर्मा वेदादं वसोनां प्राजमारोह गायत्रे तावतो रथं दरज्ञसामत्रस्तोमो वसन्तरतो ब्रह्मद्रविणाम् दक्षिणामारोह त्रिष्टुप्त्वावतो बृहत्सामा पञ्चदशस्तोमो ग्रीष्मरतो क्षत्रं द्रविणम् प्रतेजेमारोह जगाते त्वावतो वैरूपज्ञसामा सप्तदशस्तोमो वर्ष ऋतुर्विद्रविणम् उदेचेमारोहनुष्टुप्त्वावतो वैराजज्ञसामे गविज्ञसस्तोम शरदृतुफलं द्रविणम् ऊर्ध्वमारोह पङ्क्तिस्त्वावतो शाक्वररैवते सामाने प्रणवत्रयस्त्रिज्ञशो स्तोमो हेमन्तशिशिरार्तो वर्चो द्रविणाम् प्रत्यस्तन्नमो च शिराः सोमस्य त्विषेरसि तवेव मे त्विषद्भूयात् मृत्योः पाह्योजोऽसि सहोऽस्य मृतामसे हिरण्यरूप उषसो विरोक उभा इन्द्र उदितः सूर्यश्च आरोहदं वरुणमित्रगर्तं ततश्चक्षाधामदेति दिदिञ्च मित्रोऽसि वरुणोऽसि सोमस्य त्वाद्युम्नेनाभिषिञ्जाम्यग्निर्भ्राजसा सूर्यस्य वर्चसा इन्द्रस्येन्द्रियेण मरुतामोजसा क्षत्राणां क्षत्रपतिरेध्यते विद्योन्पाहे इमं देवा असपत्नज्ञसो बद्धं महते क्षत्राय महते ज्येष्ठ्याय महते जानराज्याय ममुष्य पुत्रममुष्या पुत्रमस्य विषे एषवः कुरवो राजेषवः पञ्चाला राजा सोमोऽस्माकं ब्राह्मणानाग्रराजा प्रपर्वातस्य वृषभस्य पृष्ठान्नावश्चरन्ते स्वस्य च ययानाः ता आववृत्रान्नधरा गुदक्ता अहिं बुध्न्यमनुरेयमाणाः विष्णोर्विक्रमाणमसि विष्णोर्विक्रान्तमसि विष्णोर्क्रान्तमसि प्रजापतेन त्वदेतान्यन्यो विश्वा रूपाणि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तवयज्ञस्याम पदयोरयेनाम् रुद्रयत्ते क्रविपरन्नाम
तस्मै हुतमस्य मेष्टमसि स्वाहा इन्द्रस्य वज्रोऽसि मित्रावरुणयोस्त्वा प्रशास्त प्रशिषायुणज्मे अव्याधाये त्वा स्वधाये त्वारेष्ठ फल्गो नः मरुतां प्रसवेन जयापाममनसा समेन्द्रियेण माता इन्द्रते वयन्तो रसालयुक्तासो अब्रह्मता विदसामा तिष्ठारथमधियद्वज्रहस्ता रश्मीन् देवयुवसे श्वश्वान् अग्नये ग्रापादये स्वाहा सोमाय वनस्पतये स्वाहा इन्द्रस्येन्द्रियाय स्वाहा मरुतामोजसे स्वाहा पृथिवीमातर्मामाहिग्नेशर्पो अहं त्वाम् हग्षश्चोचिषत्वसोरन्दरक्षस धोता वेदिषददधोरोणशत् दृषद्वारसदृतसद्यो मसदब्जा गोजा ऋतजा अद्रजारतं बृहत् इयदस्यायोरस्यायुर्मे देहि युङ्गसि वर्चो मे देहि ओर्गस्योर्जमये देहेन्द्रस्य वां बाहो वीर्यकृता उपावाहरामे स्योनासे सुषदासे क्षत्रस्य योनेरसे स्योनामासेद सुषदामासेद क्षत्रस्य योनिमासेद निशासादधृतौ रातो वरुणपत्स्या स्वा साम्राज्याय शुक्रतोः अभिभोरश्चयानामेतास्ते पञ्चदिशः कल्पन्ताम् ब्रह्मज्ञस्त्वं ब्रह्मासि सवितासि सत्यप्रसवो वरुणोऽसि सत्योजाः इन्द्रोऽसि विशोजा रुद्रोऽसि शुषेवः प्रियङ्कर श्रेयस्कर भूयस्कर इन्द्रस्य वज्रोऽसि तेन मेरध्याः अग्नः पृथर्धर्मणस्पतिर्जुषाणो अग्नः पृथर्धर्मणस्पतेः आद्यस्य हविषो वेतु स्वाहा स्वाहा कृता सूर्यस्य रश्मिभिर्यतध्वग्न स जातानां मध्यमेष्ठ्याय सवित्रा प्रसवित्रा सरस्वत्या वाचा त्वष्ट्रारूपे वोष्ण पशुभिरिन्द्रेणास्मै बृहस्पतेना ब्रह्मणा वरुणेनोजसाग्निना तेजसा सोमेन राज्ञाः विष्णोर्न देवतया दशम्ये मयि यज्ञं विष्णोमाप्नवाने अश्वभ्यां पच्चस्व सरस्वत्यै पच्चस्वेन्द्राय सूत्राम्ने पच्चस्व उपयामगृहेतस्यश्वभ्यां त्वा सरस्वत्यै त्वेन्द्राय त्वा सूत्राम्ने योपज्ञे सुराममश्विना नमो च आसुरे स च
विपिपानासो भस्पते इन्द्रं कर्म स्वावतम् पुत्रमेव पितरा अश्विनो भेन्द्रवधुः काव्यैर्दग्नसनाभिः तत्स्वरामं व्यपेवश्चेभिः सरस्वते त्वा बध्यवन्नभिष्णक् जानः प्रथमं मनस्तत्त्वाय सविता धियाः अग्निर्ज्योतिर्निचाय पृथिव्या अद्या भारत युक्तेन मनसा वयं देवस्य सवितुः सवे स्वर्गे युक्ताय सविता देवान् स्वायता धिया दिवम् बृहज्योतिर्करिष्यतः सविता प्रसोपादितान् युञ्जते मन उत युञ्जते धियो विप्रस्य बृहतो वे पश्चिताः देवयुनां विदे गयन्महे देवस्य सवितुः परिष्टुतिः सुजेवां ब्रह्मा पूर्व्यन्नमोभिर्विश्लोकयेतु पथ्येव सूरेः शृण्वन्तु विश्वे अमृतस्य पुत्रा आये धामानि दिव्यानि तस्थुः यस्य प्रयाणमन्वन्ययद्ययुर्देवा देवस्य महिमा नमोजसा यः पार्थिवानि विममे स एतसो रजाग्न्यसि देवस्य पितामहित्वना देव सवितः शन्नो देवीरभिष्टाय आपो भवन्तु पीतजे संजोरभिश्रावन्तु नः ॐ स्तवानमग्न आवाहयातु धानं किमेदिनं त्वं हि देव वन्दितो हन्ता तस्योर्बभूवीथ आद्यस्य परमेष्ठिञ्जाता वेदस्तनो वसन् अग्ने तौलस्य प्रासानया तथा नान्विलापय विलापन्तु यातु धाना अत्रिणो ये के मेदिनाः अथेदमग्नेनो हविरिन्द्रश्च प्रतिहर्यतम् अग्निः पूर्व आराभतां प्रेन्द्रो नदतु बाहुमान् ब्रवीत सर्वो यातु मानयमस्मेत्येत्य तस्यामते वीर्यं जातवेद प्रणो ब्रूहि यातु धानान्दचक्षः त्वया सर्वे परितप्ता पुरस्तात्तायन्त प्रब्रुवाणावपेदम् आराभस्तु जातवेदोऽस्माकार्थाय जज्ञिते दूतो नो अग्ने भूत्वा या तथा नान्विलापयाम् समग्नेय तथा नानुपाबद्धां यहावाह अथेषामिन्द्रो वज्रेणापि शीर्षाणि वृश्यतु इदं हविर्या तथा नान्नदिभेणामिवावाहत् इदं स्त्रीपमानकारिह सस्तुवताञ्जनाः अयं स्तुवान आगामदिमं स्म प्रतिहर्यतां बृहस्पते वसे लब्ध्वाग्नेतो मा विविध्यतम् यातधानस्य सोमपचिः प्रजान्नयस्त्वच स्तुवानस्यापातयः परमक्षितावारम् यत्र एषामग्ने जनीमा निवेत्थगुः आसतामत्रिणां जातवेदः तां स्तं ब्रह्माणा वावृधानो जच्चे एषां ततरहामग्नेम् अस्मिन् वसवसा बोधारयन्तीन्द्रः पूषावरोणो मित्रो अग्निः ममादित्य उत विश्वे एत देवा उत्तारस्मिन् ज्योतिष धारयन्तु अस्य देवा प्रसज्योतिरस्तु सूर्यो अग्निरुतवाहिरण्यं सपत्ना अस्मदधारे भवन्तोत्तमन्नाकमधीरोहयेमम् येनेन्द्राय समभारप्पयां सुत्तमेन ब्रह्माणा जातवेदः तेन त्वमग्नेह वर्धयेवं सा जातानां श्रेष्ठ्याम् आथे एच्येनम् ऐषां यज्ञमुतवर्चोददेहं राजस्पोषामुतचित्तान्यज्ञें सपत्ना अस्मदधारे भवन्तोत्तमन्नाकमधीरोहयेमम् इयं देवानामसुरो विराजितवसा हि सत्यावरुणस्य राज्ञाः
ततस्परिब्रह्माणः सादान उग्रस्य मण्ड्योरिधिमन्नायामि नमस्ते राजन्वरुणास्तु मन्यवे विस्तं चिग्रणजकेटी दृग्धं सहस्रामण्डान् प्रसोभामि साकं सुतं जीवाति शरदस्तभाग्यं यदुभक्तान् रोतं जिह्वया आवृजनं बहु राज्ञस्त्वा सत्यधर्मणो भुञ्जाभिवरुणादः मुञ्जामि त्वा वैश्वानरादर्णवान्माहतस्परि जातानुग्रेहावादब्रह्मचापाचिकीहिनः वषड्दे पोषण्णस्मिन् सूता वर्यमा होता कृणोतु वेथाः शिश्रातान्नार्युतप्राजातापि पर्वाणि जहतां सूतवाउ चतस्रो दिवप्रेषश्चतस्रो भूम्या उत देवागर्भं समैरजन्तं योर्नवन्तु सूतापे सूटाव्योर्नोतु वियोनिं हापयामसि श्रद्धया सुषणे त्वमवत्वं विष्कले सृजा नेवां हंसेन पीवासनेवा मज्जस्वाहातम् अवैतपृष्ठसे बाल्लं सुने जरायवत्तवेवा जरायुपज्यताम् विते एभिरद्विमेहान्नं वियोनिं विगवीनीके मातरञ्च पुत्रञ्च विकौमारञ्च जरायुना वा जरायुपज्यताम् यथा वातो यथा मनो यथा पतन्ति पक्षिणाः एवात्तन्दासमाससाकं जरायुणा पता वा जरायुपज्यताम् जरायुज प्रथम उश्रियवृषा वा तद्भजास्तनयन्नेति वृष्ट्याम् स न मृडाति तन्वारुजगोरजञ्जये कमोजस्त्रेधा वीचक्रमे अंगे अंगे शोचिषा शस्त्रयानन्नामस्यन्तस्त्वा हविषा विधेमाम् अंगान् सामङ्गान् हविषा विधेम यो अग्राभीत् पर्वा अस्याग्रभीता मुञ्चसे शक्त्या उतकासये एनं परस्पररा विवेशा यो अस्या यो अभ्रजा वा तजायश्च सुष्णो वनस्पतीञ्च जतां पर्वातांश्च सम्मे परस्मै गात्राय समस्त्वा राजमे सम्मे चतुर्भ्यो अंगेभ्यः समस्तु तन्वे मम नमस्ते अस्तु विद्युते नमस्ते स्तन इत्नवे नमस्ते अस्तस्माने येन दूडासे अस्यासि नमस्ते प्रवतो न पाचितस्तपस्तमोहासि प्रणयानस्तनोभ्यो मयस्तोकेभ्यस्तुधि प्रवातो न पान्नमा एवास्तुभ्यन्नमस्ते हेतजे तपोषे च गृण्मः विद्मते धामा परमङ्गुः यत्सामुद्रे अन्तर्निहितास्य नाभिः यान् त्वा देवा असृजन्त विश्व इषं गृह्णाना असानाय धृष्टुं सा नो मृडविदधे गृह्णाना तस्यै ते नमो अस्तु देवी भगामस्यावर्च आदिश्यधि वृक्षादिवस्रजं महाबुद्ध इव पर्वातोद्योक्पदृश्वास्ताम् एता ते राजन् कन्या वधूर्निधूयतां जम सा मातर्बध्यतां गृहेथो भ्रातरथो पितुः एता ते एकलपारा जन्तामूते परि दद्मसि द्योक्पदृश्वा आसाता आसीरष्टः समोऽप्यात् असीतस्य ते ब्रह्माणा कश्यपस्य गयस्य च अन्तः कोशमिव जावयोऽपि रक्ष्यामि ते भृगम् स्रवन्तु सिन्धावः संवाताः सम्पातत्रिणाः इमं यज्ञं प्रतिवो मे जुषन्तां संश्राव्येन हविषा जुहोमि इहैव हवमाया आत्म इह संश्रावण उतेमं वर्धयता गिरः इहैतु सर्वो यः पशुरस्मिन् तिष्ठतु यारजिः येन दीनां संस्रवञ्जुत्सासस्तदमक्षीताः तेभिर्मे सर्वैः संश्रावैर्धनं संश्रावयामसि ये सर्पिषः संस्रवन्ति क्षीरस्य चोदकस्य च तेभिर्मे सर्वैः संश्रावैर्धनं संश्रावयामसि ये एमावास्याहं रात्रिमुदस्थराजमत्रिणाः अग्निस्त्रीयो जातः स अस्मभ्यमधिब्रवत् सीतायाध्याः वरुणः सीता याज्ञिरुपावति सीतं म इन्द्रप्रायच्छत्तदङ्गयातु चातानम् इदं विष्कन्थं सहत इदं बाधते अत्रिणाः अनेन विश्वासदहेया जातानि पिशाच्याः यदि नोगां हंस यज्ञस्तुं यदि पूरुषं तन्पासीसे एन विद्या मोजिथा नोसो अवीरः
अमूर्यायन्ते योषितो हिरालोहितवासतः अभ्रातार इव जामयस्तिष्ठन्त हतवर्चतः तिष्ठा आपरे तिष्ठा पर उतत्वं तिष्ठ मध्यमे कनिष्ठिका च तिष्ठा धमनिर्मही शतस्या धमनीनां सहस्रस्य हिराणाम् अस्थरिण्मध्यमा इमाः साकमन्ता अरंसता परेवस्सिका तावते धनोर्बृहत्यक्रमे तिष्ठा तेलयाता सुखम् निर्लक्ष्मीं नलां याहन्निररातं सुवामसि अथ या भद्रातानि न प्रजाया अरातिर्नयामसि निरराणं सविता सा विषक्पदो निरहस्ता योर्वरुणो मित्रो अर्यमाम् निरस्मभ्यमनोमतीरराणा प्रेमान् देवा आसाविषः सौभागाय यत्ता आत्मनि तन्वां घोरमस्ति यद्वाकेशे एषु प्रतिचक्षाणेव सर्वं तद्वाचावाहन्मो वयं देवस्त्वा सविता सूदयत् ऋष्यापदीं वृषादतीं आशयामसि मानो विदन् विव्याधिनो मो आभिव्याधिनो विदन् आराच्छारव्या अस्मद्विषूचीरिन्द्रपातय विश्वञ्च अस्मच्छरावः पतन्तु चे अस्ताये चास्याः दैवीर्मनुष्येष वो ममामित्रान् विविध्यत यो नस्वो यो अराणस्तजात उत निष्ट्यो यो अस्मान् आभिदासाति रुद्रस्यारव्यायैतान् ममामित्रान् विविध्यतु यः सपत्नो यो सापत्नो यश्चद्विषञ्छपातिनः देवास्तं सर्वे धूर्वन्तु ब्रह्मवर्मममान्तारं दारसत् भवतु देवसोमा ॐ यां कल्पयन्ति वहतो वधूमिव विश्वरूपां हस्ताकृतान् चिकित्सवाः साराधे त्वपानुदाम एनां क्षीरषण्वती नस्वती कर्णिनी कृत्याकृता सम्भूता विश्वरूपां साराधे त्वपानुदाम एनां शूद्रकृता राजाकृता स्त्रीकृता ब्रह्मभिकृता जाजापत्या नुत्तेवा कर्तारं बन्धुरुच्छतु अनयाहमोषध्याः सर्वा कृत्या आदोदुषं यां क्षेत्रे चक्रुर्यां गोषयां वा ते पुरुषेषु अघमस्त्वघकृते सपधः सपधीयते प्रत्यक्प्रातिप्रहन्मोजधा कृत्या कृतं हनात् प्रतीचेन आङ्गिरसोऽध्यक्षो नः पुरोहितः प्रतीचैः कृत्या आकृत्या मून्कृत्या कृतो जिहि यस्तोवाच परेहीति प्रतिकूलमुदाय्यं तङ्कृत्येऽभिनिवर्तस्त्वमास्मानिच्छो अनागसाः यस्ते परोंषि सन्तधोरथस्ये वर्भुर्धिया तङ्गच्छ तत्र तेया नमज्ञातस्ते यञ्जनाः एत्वा कृत्वा लेभिरे विद्धला आभिचारिणाः शम्भिवीदिङ्कृत्या दोषाणं प्रतिवर्तपूनः सरं तेन त्वा स्नपयामसि यद्दुर्भगां प्रश्नापितां मृतवत्सामुपेहिम अपैतु सर्वं मत्पापं द्रवेण मोपातिष्ठतु यत्ते पितृभ्यो ददातो यज्ञे वा नामा जगृहुः सन्देस्याः सर्वस्मात् पापादिमामुञ्जन्तत्वोषाधीः देवेन सात् पित्र्यान्नामग्राहात् देस्यादभिनिष्कृतात् मुञ्जन्तत्वा विरुधो वीर्येण ब्रह्माणऋग्भिपया सर्षीण यथा वातश्चावयाति भूम्या रेणुमन्तरिक्षाच्छाभ्रम् एवामत्सर्वं दुर्भूतं ब्रह्मानुत्तमपायति अपक्रामनानादति विनद्दागर्दभीवा कर्त्रोन्नक्षस्वेतो नुत्ता ब्रह्माणां वीर्यावता अयं पन्था कृत्येति त्वानयामोऽभिप्रहीतां प्रतित्वा प्रहिन्मः तेनाभियाहि भञ्जच्चनस्वतीव वाहिनी विश्वरूपाकुरूटिनी पराक्ते ज्योतिरपाधन्ते अर्वागण्यत्रास्मदया न कृणुष्व परे एनेः नवतिर्नाव्याः अति दुर्गा श्रोत्यामाक्षानिष्ठा परे एहि वाता इव वृक्षान्निमृणीः पादयमागामस्वं
पुरुषमुच्छीद एषाम् कर्तॄन्निवृत्त्येत कृत्ये प्रजास्त्वाजा बोधय यान्ते बर्हिर्यां श्मशाने क्षेत्रे यान्ते बर्हिर्यां श्मशाने क्षेत्रे कृत्यां वा लगं वा निचक्षुः अग्नौ वा त्वागारः पत्येभिचेरुपाकं सन्तं धीरातराम् अनागसम् उपाहृतमनो बुद्धन्निखातं वैरं सार्यन् वा विदामकर्त्रम् तदेत आभूतं तत्राश्वा इव विवर्तताम् हन्तो कृत्या कृतः प्रजा स्वायसा असयः सन्ति नो गृहे विद्माते कृत्ये यतथा परुंषीम् उत्तिष्ठैव परे हेतो ज्ञाते किमिहेच्छासि उत्तिष्ठैव परे उत्तिष्ठैव परे हेतो ज्ञाते किमिहेच्छासि ग्रीवास्ते कृत्ये पादौ चापि कर्ष्यामि निद्रावाम् इंद्राग्नि अस्मान् रक्षतां जो प्रजानां प्रजापति इंद्राग्नि अस्मान् रक्षतां जो प्रजानां प्रजापति स्वायस असयस्तन्ति नो गृहे विद्माते कृत्ये इतथा परुंषि उत्तिष्ठैव परे हेतो ज्ञाते किमिहेच्छासि ग्रीवास्ते कृत्ये पादौ चापि कर्ष्यामि निद्रावाम् इंद्राग्नि अस्मान् रक्षतां जो प्रजानां प्रजावाति सोमो राजा अधिपामरूढिता च भूतस्य न पतायो मृडयन्तु भवा सर्वावस्थतां पापकृते कृत्याकृते दुष्कृते विद्युतं देवहेतिं यद्ये चतुष्पदे चतुष्पदे कृत्याकृता सम्भूता विश्वरूपा सेतोष्टापादि भूत्वा पुनः परे हि दुच्छुने अभ्याहाक्ताक्ता स्वारङ्कृता सर्वं भरन्ति च परे। ఓం నమో భగవత్యై మంగళమూర్తయే నమో నమః. భగవతి జయ జయ పద్మావతి హే భాగవత నికర బహుతర భయకర బహుళోద్యమ యమ సద్మాయతి హే అకుంఠ వైకుంఠ మహావిభూతి నాయకీ పద్మజ భవ యువతి ప్రముఖామర యువతి పరిచారక యువతి వితతి సరతి సతత విరచిత పరిచరణ చరణాంభోరుహే అఖిలాండకోటి బ్రహ్మాండ నాయకి శ్రీ వెంకటనాయకి శ్రీమతి పద్మావతి జయ విజయీ భవా. అనేకానేక మంది అద్భుతమైనటువంటి మూర్తిమంతమైనటువంటి స్వరూపాలతో దేవతా నికరమంతా కూడా సాక్షాత్తు సరస్వతి మొదలైనటువంటి దేవతా నికరం అనేక మంది పరిచారక యువతులంతా కూడా దేవతా స్త్రీలు అమ్మవారిని కీర్తిస్తుండగా చక్కగా అమ్మవారి కళ్యాణం సాగిందని చక్కగా ప్రవచిస్తారు స్వామి వేదవ్యాస మహర్షి తమ యొక్క అద్భుతమైనటువంటి వెంకటాచల మహాత్మ్యంలో. అటువంటి దివ్యమైనటువంటి మూర్తిమంతమైన స్వరూపిణి అమ్మవారు పద్మావతీదేవి అదిగో చక్కగా మాంగళ్య స్వరూపంలో ప్రత్యక్షమై భగవంతుని యొక్క సంకల్పానుసారం పాంచరాత్ర ఆగమ విధానంలో భాగంగా అర్ఘ్యపాద్య ఆచమనీయాది విశేషాలతో సమస్త సేవా విశేషాలను అందుకొని ఆ భగవానుడు ప్రియమైనటువంటి తన చిరునవ్వులతో సమస్త విశ్వాన్ని ఆశీర్వదిస్తూ అనుగ్రహిస్తున్నటువంటి శుభక్షణాలలో తమ యొక్క రెండు చేతులను దాచి అమ్మవారి యొక్క దివ్యస్వరూపమైనటువంటి మాంగళ్యాన్ని అమ్మవారి యొక్క కంఠసీమలో మాంగళ్యం తంతునానేన భర్తృజీవన హేతున కంఠే బద్ధనామి సుభగి సాజీవ శరదశతం అని మాంగళ్య మంత్రయుక్తంగా ఆ మాంగళ్య ధారణ సందర్భంలో ఆ దివ్య మంత్ర విశేషం సెలవిచ్చినట్లుగా ముత్తైదువ స్వయంగా భగవంతుడు అయినటువంటి వాడుగా లక్ష్మీనారాయణ స్వరూపులుగా భావించబడేటువంటి వాళ్ళై లక్ష్మీదేవిగా స్వయంగా అమ్మవారు
ఆ భగవంతుని యొక్క దివ్యమైనటువంటి ధర్మకార్య విశేషానికి తన వంతు భాగస్వామ్యంగా ఆ శాస్త్ర మర్యాదలను చెల్లిస్తూ ఆయన అందిస్తున్నటువంటి ఆ దివ్యమైనటువంటి మాంగళ్య ధారణాన్ని చిరునవ్వులతో అంగీకరించి చక్కగా స్వీకరిస్తూ విశ్వాన్ని అదిగో ఆశీర్వదిస్తూ అనుగ్రహిస్తున్నారు. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. अस्मिन्नापो विजादधाद्विषो व्रतः पुरो व्रतस्सिन्धुसृत्याय जाताः तीव्रारणलोहिनीस्ताम्रधूम्रा ऊर्ध्वा अवाचे पुरुषे तिरश्चेः को अस्मिन् रूपमादधात् को ब्रह्माणं च नामा च गातं को अस्मिन् कक्केतं कश्चरित्राणि पुरुषे को अस्मिन् प्राणमावयत् को आपानं व्यानमु समानमस्मिन् को देवोऽधिशिश्राय पुरुषे को अस्मिन् यज्ञमादधाते को देवोऽधिपुरुषे को अस्मिन् सत्यं कोऽनृतं कुतो मृत्युः कुतो अमृतम् को अस्मै वासपर्यादधात् को अस्यायुरकल्पयत् बलं को अस्मै प्रायच्छत् बलं को अस्मै प्रायच्छत् को अस्याकल्पयज्जवम् वादनतकेनाहारकरोद्रुचे पुरुषं केनान्वैन्धकेन स्वयं भवन्दादे को अस्मिन् रेतोऽन्यादधात् तन्तुरातायतामिति मेधाङ्गो अस्मिन्नध्योहत्को बाणं को नृतो दद्धौ केनेमां भूमिमोर्णोत् केन पर्याभवद्दिवं केनाभिमह्ना पर्वतान् केन कर्माणि पुरुषः केन पर्जन्यमन्वेत् केन सोमं विचक्षणं केन यज्ञं च श्रद्धां च केन अस्मिन् निहितं मनः केन श्रोत्रियमाप्नोति केनेवं परमेष्ठिनं केनेवमग्निं पुरुषः केन संवत्सरं मामे रोचनो रोचमानः शोभनः शोभमानः कल्याणः. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసి ఉన్నారు తమకమున పెండ్లికిని. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసి ఉన్నారు తమకమున పెండ్లికిని. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. సూసకాల పేరంటాండ్లు శోభాన పాడరో సూసకాల పేరంటాండ్లు శోభాన పాడరో మోసపోక ఇట్టే ముహూర్తమడుగరో. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు
यो ब्रह्मा संवत्सरं मामे केन देवाम् अनुक्षेत केन दैवाजनेर्विशाः केनेदमन्यन्नक्षत्रं केन सत्क्षत्रमुच्यते ब्रह्मा देवाम् अनुक्षेत ब्रह्मदैवाजनेर्विशाः ब्रह्मेदमन्यन्नक्षत्रं ब्रह्म सत्क्षत्रमुच्यते केनेयं भूमिर्विहिता केनद्योरुत्ताराहिता केनेदमूर्ध्वन्तरियक्षान्तरिक्षं विचोहितं ब्रह्माणा भूमिर्विहिता ब्रह्मद्योरुत्ताराहिता ब्रह्मेदमूर्ध्वन्तरियक्षान्तरिक्षं विचोहितं मूढानामस्य संसेव्याधर्वा हृदायञ्चयते मस्तिष्कादूर्ध्वप्रैरायत्मवामानोऽधिशीर्षतः तद्वा अधर्वणः शिरो देवकोशः समुज्झितः तत्प्राणो अभिरक्षति शिरो अन्नमथो मनाः ऊर्ध्वो न सृष्टास्तिर्यङ् सृष्टा सर्वादश पुरुषा आबभूवाम् प्रञ्जो ब्रह्माणो वेद यस्याः पुरुष उच्यते प्रञ्जो ब्रह्माणो वेद यस्याः पुरुष उच्यते यो वेदां ब्रह्माणो वेदामृतेनावृतां पुरम् तस्मै ब्रह्माज ब्राह्माश्च चक्षुः प्राणं प्रजान् दाधुः न वै तञ्चक्षुर्जहाति न प्राणो जरसः पुरा परञ्जो ब्रह्माणो वेद यस्याः पुरुष उच्यते अष्टाचक्रानवद्वारा देवानां पुरा योध्यां तस्यां हिरण्यजकोशस्वर्गो ज्योतिषावृतः तस्मिन् हिरण्यजे कोशे त्रिजारे त्रिप्रातिष्ठिते तस्मिन् यद्यक्षमा आत्मन्वत्तद्वै ब्रह्मविदो विदुः प्रभ्राजामानां हरिणीं यशसा सम्परिवृतां पुरं हिरण्ययीं ब्रह्मा विवेशापाराजिताम् अयं मे वर्णो मनिस्सापत्नक्षया नो वृषा तेनाराभस्त्वं शत्रून् प्रमृणीहितरस्यतः प्रेणान् शृणिः प्रमृणाराभस्त्वमणिस्ते अस्तु पुर एता पुरस्तात् अवारयन्तवर्णेन देवा अभ्याचारमसूराणां स्वस्वाहा अयं मणिर्वारणो विश्वभेदसहस्राक्षो हरितो हिरण्यजाः स ते शत्रून् अधारान् पादयाति पूर्वस्तान् दब्नुः ये त्वा द्विषन्ति ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा ಎಲಮಿನಿಯಡ
చెప్పి